नमस्कार। अद्य भारतसर्वकारेण प्रायोजिताया स्नातकोत्तर पाठशालायां भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अद्यतनीयः यः खलु पाठः वर्तते स वर्तते षड्विंशतितमः पाठः दृक्कर्मसाधनम्। एवञ्च यत् खलु पत्रं वर्तते तद्वर्तते षोडशं पत्रं ज्योतिषशास्त्रेतिहासः स्वशास्त्रीयनिबन्धश्च। वस्तुतः यथा वयं जानीमः मित्राणि, यत् प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते, अर्थात् प्रयोजनं विहाय कोऽपि मन्दोऽपि मूढोऽपि जनः कस्मिन्नपि कार्ये उद्यतो न भवति। तर्हि वयं सुबुद्धाः कथं कस्मिन्नपि कार्ये उद्देश्यं विहाय उद्यतो भविष्यामः। अथ पाठस्यास्य अध्ययनात् पूर्वं पाठस्य कानिचित् उद्देश्यानि प्रतिपादितानि सन्ति पाठस्य आरम्भे। वस्तुतः अस्य पाठस्य कानि च उद्देश्यानि सन्ति पश्यन्तु तावत्। वस्तुतः ज्योतिषशास्त्रीयं यः खलु पाठः पठिष्यति स तु ज्योतिषशास्त्रीयं दृक्कर्मविषयकं तत्त्वज्ञाने दक्षः भविष्यति। वा दृक्कर्मसाधने के विषयाः सन्ति येषां ज्ञानेन दृक्कर्मादीनां साधनम् अस्माभिः सारल्येन कर्तुं शक्यते। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते दृक्कर्मविषये दक्षता आगमिष्यति। अर्थात् यः खलु पाठः पठिष्यति स तु दृक्कर्मसाधनं सारल्येन कर्तुं समर्थो भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते दृक्कर्मसाधनाय सारल्यं भविष्यति। अर्थात् वयं जानीमः यत् सारल्येन यत् अभ्यासेन सर्वे विषयाः सरलाः भवन्ति। तेनैव प्रकारेण अत्रापि यः खलु पाठेऽस्मिन् प्रतिपादितानां दृक्कर्मादीनां साधनं वारं वारं करिष्यति स तु दृक्साधने निपुणः भविष्यति वा सारल्यं प्राप्स्यति। तदनन्तरं यत् खलु उद्देश्यं वर्तते तद्वर्तते ज्योतिषशास्त्रे दृक्कर्मविषयस्य भूमिकावगमने सहायको भविष्यति। तदनन्तरं दृक्कर्मविषयकः सम्यक् बोधः भविष्यति करिष्यति वा यः खलु पाठः पठिष्यति। मित्राणि, वस्तुतः पाठस्यास्य अध्ययनात् पूर्वं पाठस्यास्य परिचयः अत्र मया समुपस्थाप्यते। यथा वयं जानीमः यत् सनातनवैदिकपरम्परायां 14 विद्यानां निर्देशः वर्तते। यथा षडङ्गं विस्तृता वेदा, धर्मशास्त्रं पुराणकं, मीमांसा तर्कमपि च एता विद्याश्चतुर्दश। अर्थात् षडङ्गसहिताः वेदाः, धर्मशास्त्रं, पुराणं, मीमांसा, न्यायश्च एतासु 14 विद्यासु मध्ये वेदाङ्गविद्यायां ज्योतिषशास्त्रस्तु वेदस्य चक्षुः वर्तते। यथा नराः नेत्राभावे लोकेऽस्मिन् किमपि द्रष्टुम् अक्षमाः सन्ति, तथैव ज्योतिषज्ञानाभावेपि शुभाशुभकालस्य निर्धारणं, बहुविधसंस्कारक्रियाः यथा विद्यादि प्रारम्भे मुहूर्तः, व्रतपर्वादिकं ज्ञानं, देवमूर्तिप्रतिष्ठायाः शुभकालो, सामुद्रिकस्य ज्ञानम्, अंगविद्या, स्वप्नादिविचारः, शकुनापशकुनविचारः, तदनन्तरं विवाह, उपनयनं, चौलादिकं, नराणां भाग्यं, भूत भविष्य वर्तमानस्य ज्ञानं वा न कर्तुं शक्नुवन्ति। अनेनैव प्रकारेण ज्योतिषशास्त्रेण वा अनेनैव माध्यमेन नराणां जन्मजन्मान्तरेषु कृतकर्मणां सुफलं दुष्फलं वा भविष्यति एतस्य ज्ञानं भवितुं शक्नोति। वस्तुतः यथा वयं जानीमः यत् फलितशास्त्रेऽपि उक्तं वर्तते यत् शास्त्रमिदं कीदृशं वर्तते। यथा इदं शास्त्रं तत्र कृतकर्मणां शुभाशुभफलानां प्रतिपादनं करोति। यथा तमसि स्थापितानां वस्तूनां दीपः, तत्तु यत् खलु दीपं वर्तते तदेव तेषां प्रकाशनं करोति। तथैव फलं ज्ञात्वा दुष्टकर्मफलस्य यातनाभ्यः विमुक्तये उपायानामपि निर्देशः कृतो वर्तते। ज्योतिषशास्त्रमेव प्रत्यक्षशास्त्ररूपेण स्थित्वा लोकोपकरणे संलग्ने विद्यते। सिद्धान्तसंहिता होरादि त्रिस्कन्धात्मकं ज्योतिषशास्त्रं सर्वेषां शास्त्राणां मूर्धनि राजते।
यथोक्तमपि वर्तते यथा यथा शिखा मयूराणां नागानां मणयो यथा तद्वद् वेदांगशास्त्राणां ज्योतिषं मूर्धनि तिष्ठति। ज्योतिषशास्त्रे एव वास्तुशास्त्रं, शकुनज्ञानं, रमलविद्या, यवनज्योतिषं, ताजिकम्, अंकविद्या, स्वरशास्त्रं, सामुद्रिकविद्या, अंगविद्या, लक्षणविद्या प्रभृतयः विषयाः समाहिताः सन्ति। ज्योतिषशास्त्रं कालविधानशास्त्रमपि कथ्यते। कालविभाजने सूर्यचन्द्रग्रहयोः महती भूमिका वर्तते। तस्मादेव मैत्राण्युपनिषदि सूर्यं कालस्य योनिरूपेण निगदितं वर्तते। यथा सूर्यो योनिः कालस्य कालसंज्ञामादित्यम् उपासीत् आदित्यो ब्रह्म इत्यनेन प्रकारेण कालमेव धराधारको वर्तते। ज्योतिषशास्त्रस्य ग्रहनक्षत्राणि च प्रमुखकारकाः सन्ति। यथा ग्रहनक्षत्रमाध्यमेन एव शुभाशुभफलस्य नराणां पूर्वकृतशुभाशुभकर्मफलस्य चापि ज्ञानं भवति। ज्योतिषशास्त्रे ग्रहाणां नवसंख्या निर्धारिताः वर्तते। ते च सूर्य, चंद्र, भौम, बुध, गुरु, शुक्र, शनि, राहु, केतवश्च वर्तन्ते। सूर्यस्तु आत्मतत्त्वस्य अधिष्ठाता सिंहराशेः स्वामी, चंद्रः प्राणस्वरूपः कर्कराशेः अधिपतिः, भौमः पराक्रमशीलश्च इच्छाशक्तिसम्बन्धितः मेषवृश्चिकराशयोः स्वामी वर्तते। बुधः बुद्धिकारकः, मिथुनकन्याराश्योः स्वामी, गुरुः आध्यात्मशक्तिस्वरूपः ज्ञानकारकः। तेनैव प्रकारेण धनुर्मीनयोः स्वामी अपि वर्तते। अनेनैव प्रकारेण शुक्रः तत्र कामनाया उत्पादकः सुख ऐश्वर्यकारकः। अनेनैव प्रकारेण वृषतुलाराशयोः स्वामी अपि वर्तते। शनिः प्रकृत्याधिष्ठाता सेवाभावोत्पादकः कुंभमीनराशयोः स्वामी वर्तते। राहुकेतौ छायाग्रहरूपेण पापकृत्या जनान् स्वस्वकृतपापकर्मणः फलदौ च भवतः। अनेन प्रकारेण ज्योतिषशास्त्रं ग्रहाणां विविधपरिणामेन सुसमृद्धं वर्तते। ज्योतिषशास्त्रे दिक्कर्मसाधनप्रकरणमपि ग्रहाश्रयभूतं वर्तते। अतः किमिदं दिक्कर्म एतद्विषये पश्यामः। वस्तुतः दृशः कर्म इति दृक्कर्म भवति, अर्थात येन प्रकारेण वा येन संस्कारेण ग्रहाः दृष्टिगोचराः वा दृक्सिद्धाः भवन्ति तदेव दृक्कर्म नाम। दृक्कर्म साधनार्थं सूर्यसिद्धान्तग्रन्थे आदौ किं किं साधनीयम् एतद्विषये दृक्कर्म साधनोपकरणानि निरूपितं वर्तते सूर्यसिद्धान्तग्रन्थेऽस्मिन्। यथोक्तमपि वर्तते, पश्यन्तु तावत् तत्र श्लोकः अयं श्लोकः। कृत्वा दिनच्छपामानं तथा विक्षेपलिप्तिकाः नतोन्नतं साधयित्वा स्वकालग्नवशात्तयोः चेत् अस्यार्थः क्रियते। कृत्वा अर्थात साधनं कुर्यात्, दिनच्छपामानम् अर्थात दिनरात्रिमानं च, तथा इतोपि विक्षेपलिप्तिकाः अर्थात विक्षेपो नाम सरः, लिप्तिका इत्युक्ते कला, तदा सरकलाः। नतोन्नतम् अर्थात नतकालस्य उन्नतकालस्य च स्वकालग्नवशातयोः अर्थात स्वस्वलग्नद्वारा उक्तनतोन्नतं साधनीयम्। पश्यन्तु तावत् अस्य स्पष्टार्थः केन प्रकारेण अवगम्यते। अर्थात दृक्कर्म साधनार्थं ग्रहाणां दिनमानं रात्रिमानं च संसाध्य सरकलानां साधनं कृत्वा स्वस्वलग्नवशात् नतकालस्य उन्नतकालस्य च साधनं कुर्यात्। तदनन्तरं दृक्कर्म विषये अहम् अत्र प्रतिपादयामि। वस्तुतः दृशः कर्म एव दृक्कर्म, अर्थात शास्त्रोक्त विधिना गणितागतो ग्रहः क्रांतिवृत्तीयो रास्यादिको भवति। यद्यपि सूर्येतराग दृष्टिपलब्धाः ग्रहाः क्रांतिवृत्तात् सराग्ने पृष्ठे वा स्वस्वविमण्डले तिष्ठन्ति। यदा क्रांतिवृत्तस्थानाम् उदयास्तौ भवतः नो तदानीं सराग्रगतानां ग्रहाणाम् उदयास्तौ भवति। यतोहि यदा क्रांतिवृत्तस्थं ग्रहस्थानं क्षितिजम् आयाति तदा सराग्रस्तो ग्रहः क्षितिजात् किंचित् उपरि किंचित् अधो वा तिष्ठति, तत्तु सर्वसादेव भवति। यदा कदम्बस्थानं क्षितिजगतं स्यात् तदा कदम्बप्रोक्तं क्षितिजवृत्तमेव, अतः तदा स्थानं बिम्बञ्च
तुल्यकालमेव क्षितिजस्थे भवतः, अन्यथा कदम्बपुरोतवृत्तस्य क्षितिजान्तरित्वात् अंतरम उत्पद्यते तदेव दृक्कर्म नाम इति। एवमत्र ग्रहस्थानं क्रांतिवृत्ते भवति, परन्तु ग्रहबिंबं ग्रहविमण्डले, अतः विमण्डलगत क्रांतिवृत्तस्थग्रहयोः उदयकालयोः अंतरमेव दृक्कर्मकालः, अथवा स्थानोदय बिंबोदय समयांतरकालो दृक्कर्मकालो इदमपि भवितुमर्हति लक्षणमिदम्। तत्र दृक्कर्म आयनाक्ष भेदेन द्विविधं प्राप्यते। तत्र ध्रुवप्रोत समप्रोत वृत्तयोः अंतरम आक्षजं दृक्कर्म, अनेनैव प्रकारेण ध्रुवप्रोत कदम्बप्रोत वृत्तयोः अंतरम आयनं दृक्कर्म इति भवति। अनयोः संस्कारेण समप्रोत कदम्बप्रोत वृत्तयोः अंतरम स्पष्ट दृक्कर्म इति कथ्यते। अत्र पश्यन्तु क्षेत्रेऽस्मिन् यत् केन प्रकारेण कीदृशं स्वरूपं वर्तते। अत्र क्षितिजवृत्तमपि वर्तते, तत्र ग्रहोऽपि वर्तते, विमण्डलोऽपि वर्तते, क्रांतिवृत्तमपि वर्तते। एते सर्वे तत्र स्पष्टाः भविष्यन्ति क्षेत्रपरिचये। वस्तुतः अत्र वि वर्तते, तत्तु विमण्डले ग्रहबिम्बं, तत्र क्रावृ इत्युक्ते क्रांतिवृत्तं, ग्रग इत्युक्ते आक्षदृक्कर्मकलाः, स्थाग्र अर्थात आयन दृक्कर्मकलाः, अस्थाग्र अर्थात अस्था और एवंच ग्र स्वर विशेषः अत्र अस्पष्ट दृक्कर्मकलाः, ग्र वि स्वर विशिष्ट ग्र अत्र ज्या आक्षजं बलनं वर्तते, वि ग्र एवंच स्वर विशिष्ट ग तत्र ग्रहस्य आयन बलन कोटिज्या वर्तते। सूर्य सिद्धान्तेपि निरूपितं वर्तते। पश्यन्तु तावत् श्लोकोऽयं यत् विश्वच्छाययाभ्यस्तात् विक्षेपात् द्वादशोद्धृतात् फलं स्वनतनाडिघ्नं स्वदिनार्ध विभाजितं लब्धं प्राच्यामृणं सौम्ये विक्षेपे पश्चिमे धनं दक्षिणे प्राक् कपाले स्वं पश्चिमे तु विपर्ययः। अर्थात विश्वच्छायाभ्यस्तात् अर्थात अक्षभया गोडितात् ग्रह विक्षेपात् आनीयात् द्वादशोद्धृतात् अर्थात द्वादश संख्या भक्तात् फलम अर्थात यल्लब्धम तत् स्वनत नाडिघ्नम अर्थात विक्षेप संबंधित ग्रहस्य नत घटिभिः गुणितं तस्य एव स्वदिनार्थ विभाजितम अर्थात दिवसे दिनार्धेन भक्तम रात्रो अर्थात रात्रार्धेन भक्तम लब्धम अर्थात उक्त प्रकारेण क्रिया प्राप्त फलम प्राच्याम ऋणे अर्थात प्राक्कपाले ग्रहे हीनम सौम्ये अर्थात उत्तरे विक्षेपे अर्थात विक्षेप करणात् पश्चिमे धनम अर्थात पश्चिम कपाले योजयेत दक्षिणे तथा विक्षेपे तु इत्युक्ते तदुत्पन्नं फलं प्राक् कपाले स्वम अर्थात प्राक् कपाले योज्यम पश्चिमे अर्थात पश्चिमे कपाले तु अवश्यमेव तस्य विपरीत क्रियायाम अर्थात हीनं कुर्यात् चेत् अस्य व्याख्या प्रसंगे विचार्यते वा सरलार्थ प्रसंगे विचार्यते तदा अक्षभया ग्रहसरात् गुणितात् द्वादश संख्यया विभाजनेन यल्लब्धं तत् स्वनत घटिभिर् तत्र घटिभिर्निघ्नं स्वदिनार्धेन रात्रौ सति रात्रार्धेन भक्तं लब्धफलादिकं ग्रहेषु धनं ऋणं वा कुर्यात् यथा उत्तरसरात् पूर्वकपाले ऋणं कार्यं पश्चिमकपाले च धनं कार्यं तथा च दक्षिणसरात् पूर्वकपाले धनं कार्यं पश्चिमकपाले च ऋणं कार्यम् इति स्पष्टं वर्तते। पश्यन्तु तावत् उदाहरणमिदम् अत्र ग्रहविक्षेपः गुणितफलभा एवञ्च द्वादशभिर्चेद् भाजिते तदा लब्धिः आयाति तदनन्तरं लब्धि गुणित ग्रहणत घटी तदनन्तरं दिनार्धेन विभज्य पुनः द्वाभ्याम् अर्थात रात्र्यार्धेन विभाजिते सति यदि विक्षेपः उत्तरे तदा पूर्वकपालस्थे ग्रहभोगांशे वियुक्तं पश्चिमकपाले ग्रहे धनं कार्यं तदा आक्षदृक्कर्म संस्कृतो ग्रहो भवति इति तु स्पष्टमेव वर्तते। एवमेव ग्रहभोगांशाः ग्रहभोगांशे चेत् राशित्रय योज्यते तदा रात्रिभोगांशाः भवन्ति। भोगांशमानस्य क्रांतिः संसाध्य ततः क्रांत्यंश गुणित विक्षेपकला इत्युक्ते गुणनफलं विकलात्मकम् आयन्द्रिकर्म भवति। तत्र क्रांति विक्षेपयोः भिन्नदिक्ते धनं कार्यम् एवञ्च एकदिशोः ऋणं कार्यम् इति सिद्धान्तेऽपि उक्तं वर्तते। तदा सराग्रस्तो पृष्ठस्थो वा ग्रहः दिक्सिद्धो भवति। एवम् अत्र दृश्यते यत् यथा यथा अक्षांशाः वर्धन्ते तथा तथा आक्षदृक्कर्म अपि वर्धते। एवं यदि कस्यापि स्थानस्य याम्यत्र वृत्ते ग्रहस्य आक्षदृक्कर्म शून्यः भवति एतेन सिद्ध्यति यत्
यदि ग्रहः क्षितिजे भवति तदा सरः गुण्यते पलभया एवंच द्वादशभिः राशिभिर्विभाजिते दृक्कर्म प्राप्यते। एवंच याम्योत्तरे ग्रहस्य दृक्कर्म शून्यः भवति तन्मध्ये त्रैराशिक गणितेन दृक्कर्म साध्यते। वस्तुतः जिनाधिकाक्षदेशे कदम्ब समवृत्तस्य सदैव क्षितिजोर्ध्वगतत्वात् बिंबोदय समये क्षितिजाद अधः स्थान बिंदुर्भवति अतः तस्योदये बिंबोदयात् पश्चात् भवति। सौम्यगोले सौम्यसरे यदि याम्यः सरः तदा बिंबोदयात् पूर्वमेव स्थानयोदयः स्यात् तथा याम्यगोले तु सौम्यः सरः बिंबोदयात् पश्चात् स्थानोदयः याम्यसरे तु पूर्वम स्थानोदयः पश्चात् बिंबोदयो भवति। जिनाल्पाक्षदेशे तु ध्रुवस्थानात् कृतस्य जिनवृत्तस्य खण्डं तत्र सौम्यस्थानात् अधोगतं भवति। क्षितिजनिष्ठे कदम्बे तु अस्पष्ट दृक्कर्माभावः तत्र युगपद बिंब स्थानयोः उदय असंभवात्। सौम्यगोले सौम्यसरे तु प्रथमं स्थानोदयः तनुः बिंबोदयः याम्यसरे सति बिंबोदय समयात् पूर्वमेव स्थानोदयो भवति इति तु स्पष्टमेव। याम्यगोले सौम्यसरे प्रथमं स्थानोदयः पश्चात् बिंबोदयो भवति। याम्यसरे स्थानोदयात् प्रागेव बिंबोदयः स्यात्। स्थानोदय काले बिंबस्य क्षितिजोर्ध्वगतत्वात् आयन दृक्कर्म आक्ष दृक्कर्मयोः साधन विषये सूर्य सिद्धांत ग्रंथे तत्र साधन विधि प्रदत्ता वर्तते। यथा पश्यन्तु तावत् आक्ष दृक्कर्म साधनं केन प्रकारेण भवति इति तु प्रतिपाद्यते मया अत्र। आक्षजं दृक्कर्म साधनाय वा आक्ष दृक्कर्म साधनाय बिंबोपरिगत समप्रोत ध्रुवप्रोतयोः अंतरं क्रांतिवृत्तीयं कलात्मकं नाड़ीवृत्ते तयोर अंतरम अस्वात्मकम आक्षजं दृक्कर्म भवति अहोरात्रवृत्ते च तथैव बोध्यम्। तत्र आक्ष दृक्कर्म साधनार्थम् अत्र क्षेत्रं प्रदर्श्यते मया। पश्यन्तु तावत् क्षेत्रेऽस्मिन् वा चित्रेऽस्मिन् वा आलेखेऽस्मिन् अत्र क्षेत्रेऽस्मिन् स्थानानि तत्र निर्दिष्टानि सन्ति। तत्र नाड़ीवृत्तस्तु वर्तते क्रांतिवृत्तोपि वर्तते। अत्र वि क्षेत्रेऽस्मिन् अस्वात्मकम् आक्षजं दृक्कर्म अर्थात् अहोरात्रवृत्ते नाड़ीवृत्ते च स्वरविशिष्ट च इत्युक्ते चापं वर्तते। पु च अर्थात् क्रांतिवृत्त संबंधी चरम पु च अर्थात् बिंबीय चरम अनयोः अंतरम च स्वरविशिष्ट च आक्ष दृक्कर्म भवति। परंच इत्थं महति सरे सराल्पत्वे तु स्वल्पान्तरात् तत्र क्षितिजे अक्षज्या तुल्य मित्यादि वचनात् अस्था अर्थात् अक्षांशः ततः वि इत्युक्ते समकोणः सरलांगिकारात् तदनन्तरं स्था अवि अर्थात् लंबांशः वि अस्था त्रिभुजे अनुपातः क्रियते। अर्थात् लंबज्जायाम् अस्पष्टसरज्जा तदा आक्षजवलनज्जायां किमिति। तदनन्तरं द्विज्यावृत्तीय दृक्कर्मासवः भवन्ति। पुनः अस्पष्टसरज्जा गुणित अक्षज्जा चेत् लंबज्जया विभज्यते तदा अस्पष्टसरज्जा गुणित पलभा विभाजिते चेत् द्वादशभिर्विभाज्यते तदा निष्पत्ति साम्यात् अतः द्वितीयोनुपातः क्रियते। अत्र अस्पष्टसरज्या चेत् पलभा गुण्यते तदनन्तरं त्रिज्या संगुण्य द्विज्या गुणित द्वादशभिर्विभाजिते तदा नाड़ीवृत्ते अथ दृक्कर्मासु मानं क्रियते। तदनन्तरम् आयन दृक्कर्म इत्यस्य प्रतिपादनं मया अत्र क्रियते। यद् आयन दृक्कर्मस्य साधनं केन प्रकारेण भवति। अत्र सत्रिभग्रहज क्रांतिः भागघ्ना क्षेपलिप्तिकाः विकलाः स्वमृडं क्रांतिर क्षेपयोर्भिन्नतुल्योः अर्थात् सत्रिभग्रहज क्रांति भागघ्नाः अर्थात् सत्रिभग्रहस्य क्रांतिः अर्थात् भागगुणितः विकलः अर्थात् विकलात्मकः फलं स्वमृणम् अर्थात् धनं ऋणं वा स्वम् इत्युक्ते धनं ऋणम् इत्युक्ते ऋणम् अस्पष्टमेव वर्तते। क्रांतिर्विक्षेपयोः भिन्नतुल्ययोः अर्थात् क्रांतिसरयोः समत्वे भिन्नत्वे च अत्र सत्रिभग्रहस्य क्रांत्यंशद्वारा शरकलागुणितं कृत्वा आयनदृक्कर्म विकला भवति। एताः विकलाः सत्रिभग्रहस्य क्रांतिसरयोः समदिक्त्वे सति ग्रहे ऋणं कुर्यात् भिन्नदिक्त्वे सति धनं कुर्यात् इति तु अस्पष्टमपि वर्तते। तदनन्तरं दृक्कर्म इत्यस्य उपपत्तिः प्रसंगे यदा विचार्यते अत्र आयन दृक्कर्म प्रदर्श्यते मया।
तत्रादौ क्षेत्र प्रदर्शन पूर्वकं स्पष्टीकरणं प्रस्तूयते। पश्यन्तु तावत् क्षेत्रेऽस्मिन् कीदृशं स्वरूपं भवति। अत्र श ध्रु पु व्री क्रा व्री एतानि स्थानानि सन्ति क्षेत्रेऽस्मिन्, येषां परिचयः मया अत्र समुपस्थाप्यते। अत्र स्था इत्युक्ते स्थानीय आयनं बलनम्, अस्था इत्युक्ते क्रान्तिवृत्ते आयन दिक्कर्मकला, अ इत्युक्ते आयन दिग्ग्रहः। अत्र ध्रुविस्था त्रिभुजे अनुपातः क्रियते, अर्थात् स्थानीय आयन बलनज्या गुणित सरज्या चेत् द्विज्या विभाजिते तदा आयन दिक्कर्मासु ज्या भवति। एवंच चेद 1800 गुणित स्थानीय आयन बलनज्या गुणित सरज्या चेद रास्यादुभिः द्विज्या गुणित रास्यादुभिः विभाजिते तदा आयन दिक्कर्म कला भवति इति। पुनः तदनन्तरं 1800 गुणित स्थानीय आयन बलनज्या गुणित सरज्या चेत द्विज्या गुणित रास्युदयासुभिर्विभाजिते तदा आयन दिक्कर्म कला भवति इति तु स्पष्टमपि वर्तते। अत्र वि स्था अत्रिभुजे अनुपातः क्रियते। अत्र वि इत्युक्ते बिंबीय आयनं बलनम्, अ इत्युक्ते यष्टिचापः, वि स्था इत्युक्ते मध्यमसरः। अतोनुपातः क्रियते यत् शरगुणित आयन बलनज्या चेद यष्टिभिर्विभाजिते तदा अस्था आयाति। तदनन्तरं चापीय त्रिभुजत्वात् मध्यम सरज्या गुणित आयन बलनज्या चेद यष्ट्या विभाजिते तदा आयन दिक्कर्मकला भवति इति तु। पुनः मध्यम सरः गुणित आयन बलनज्या चेद यष्ट्या विभाजिते तदा आयन दिक्कर्मकला भवति। अत्र विलस्था त्रिभुज माध्यमेन अस्य संसाधनं क्रियते। अत्र सरज्या गुणित अयनवलनज्या चेत् त्रिज्या विभाजिते तदा किं भवति, तदा विलज्या लभ्यते। वस्तुतः दृक्कर्म प्रयोजनस्य विषये इदम् आसीत् दृक्कर्मस्य साधनम्, अर्थात् दृक्कर्मस्य साधनं केन प्रकारेण भवति। तदनन्तरम् एतेषां सर्वेषां विषयाणां किं प्रयोजनं वर्तते, एतस्य साधनार्थं एतेषां समेषां विषयाणां संसाधनात् किं भविष्यति वा येषाम् उपयोगः कुत्र भविष्यति, तदा इत्यस्मिन् प्रसंगे वक्ष्यते सूर्यसिद्धान्तग्रन्थे। तत्र स्वयं भगवत अर्थात् ग्रहनक्षत्रयोगेषु ग्रहास्तोदय साधने शृंगोन्नतौ तु चंद्रस्य दिक्कर्मादा विदाम स्मृतम्। अर्थात् चेत् ग्रहाणां योगः वर्तते, युतिः वर्तते, अर्थात् ग्रह नक्षत्र योगेषु नक्षत्राणां ग्रहाणां युति ग्रहाणांच युतिषु, अर्थात् चेत् एतेषां युतिः संसाधनस्य इच्छा वर्तते। सारल्येन वक्तुं शक्नुमः वयं यत् दृश्यपदार्थानां ज्ञानार्थं तदनन्तरं ग्रहास्तोदय साधने अर्थात् ग्रहाणाम् उदयास्तयोः साधने च शृंगोन्नतौ अर्थात् शृंगोन्नति साधने। वस्तुतः शृंगोन्नति इत्यस्य चर्चा शास्त्रेषु प्रतिपादितं वर्तते। अस्य प्रत्यक्ष प्रभावो भूमौ आपतति। तत्र समर्घता महर्घता विषये शृंगोन्नतिम् अधिकृत्य बहुषु स्थानेषु अस्य फलमपि प्रतिपादितं वर्तते। अर्थात् उदंगुन्नतं शुभकरं दक्षिणोन्नतो न शुभ इत्यनेन प्रकारेण। तदनन्तरं तु इत्युक्ते निश्चयेन चंद्रस्य अर्थात् चंद्रग्रहणस्य दृक्कर्मादा विदाम अर्थात् प्रथमं दृक्कर्म स्मृतम अर्थात् कथितं वर्तते। अत्र अस्य व्याख्या चेत् श्लोकस्य विचार्यते। अर्थात् नक्षत्राणां ग्रहाणांच युति साधने अर्थात् ग्रहाणाम् उदयास्तयोः साधने चंद्रस्य शृंगोन्नति साधने वा साधनकर्मणि सर्वप्रथमं दृक्कर्म साधनस्य निर्देशः कृतो वर्तते। वस्तुतः कानां युतिः अस्मिन् संबंधे यदा विचार्यते चेत् सूर्येण सह कोऽपि ग्रहः आगच्छति तदा तु तस्य लोपः भविष्यति वा अदर्शनं भवति एव। अनेनैव प्रकारेण चेत् चन्द्रेण सह आगच्छति तदा तु समागमः इति कथ्यते। तत्र उभौ अपि अस्पष्ट दृग्योग्याः तत्र सन्ति, अतः येषां संसाधनेपि दृक्कर्मस्य आवश्यकता भवति एव। शृंगोन्नति साधनार्थम् अर्थात् शृंगोन्नति इत्यस्य प्रभावोपि यथा मया कथितं यत् भूमौ आपतति। अर्थात्
येषां संहितादिग्रन्थेषु अस्य शृङ्गोन्नतिम् अधिकृत्य बहुशः प्रतिपादनं वर्तते। अर्थात चेत् उत्तरशृङ्गः उन्नतः वर्तते तदा किं भविष्यति, चेत् दक्षिणशृङ्गः उन्नतः वर्तते तदा किं भविष्यति। अस्य व्यापारे महद् प्रभावः दृश्यते संसारेऽस्मिन् वा जगति। तदनन्तरं चन्द्रग्रहण साधन प्रसंगे वस्तुतः गृह्यते अनेनेति व्युत्पत्त्या ग्रहणशब्दस्योत्पत्तिर्जायते। यथा वयं जानीमः, चेत् कोऽपि ग्राहकः ग्राह्यं गृह्णाति तदेव ग्रहणं। ग्रहणमपि तत्र चेत् ग्रहणस्य साधनं संसाधनं वा अस्माभिः क्रियते तदा ग्रहणमपि दृश्यपदार्थः वर्तते। तत्र जनानां कृतेपि स तु चमत्कृतो भवति। भूस्थाः जनाः सूर्यग्रहणं वा चन्द्रग्रहणं सामान्यतया पश्यन्ति। अतः तेषामपि संसाधनार्थम् अर्थात् स्पर्शस्य संसाधनार्थं, सम्मिलनस्य संसाधनार्थं, मध्यग्रहस्य संसाधनार्थं, उन्मिलनस्य संसाधनार्थं वा मोक्षादि प्रभृति विषयाणां संसाधनार्थमपि दृक्कर्म इत्यस्य आवश्यकता भवति। तदनन्तरं ग्रहनक्षत्रयोः युत्यर्थं तत्र दृक्कर्मस्य प्रतिपादनं वर्तते। ग्रहनक्षत्रयोः युतिः कथं भवति पश्यन्तु तावत्। चेत् कस्मिन्नपि नक्षत्रे तत्र नक्षत्रग्रहयोः योगः इत्थमपि वक्तुं शक्नुमः यत् तत्र तु असम्भवो वर्तते। परञ्च चेत् कोऽपि नक्षत्रसापेक्षिको ग्रहः भवति तदा तस्य युतिः अपि कथ्यते। अतः ग्रहनक्षत्रयोः युतिः अपि शास्त्रेषु प्रतिपादितं वर्तते। अर्थात् कस्मिन् नक्षत्रेण सह कस्य ग्रहस्य संयोगः स्यात् तदा किं फलं भविष्यति वा चन्द्रम् अधिकृत्य संहितादिग्रन्थेषु फलान्यपि प्रतिपादितानि सन्ति। अर्थात् चन्द्रः अस्मिन् नक्षत्रेण सह तदा इदं फलं भविष्यति, चन्द्रः अस्मिन् नक्षत्रेण सह तदा इदं फलं भविष्यति, चन्द्रः अस्मिन् नक्षत्रेण सह तदा इदं फलं भविष्यति। अतः ग्रहनक्षत्रादीनां युति संसाधनार्थम् अपि दृक्कर्म द्वयमिदम् आवश्यकं वर्तते। अतः प्रथमं नक्षत्रग्रहयोः दृक्कर्मकार्यं, तदनन्तरं च क्रियाकार्य। दृक्कर्म संस्कारेण संस्कारिताः ग्रहाः तत्र अस्फुटदृश्यत्वं यान्ति वा इत्थमपि वक्तुं शक्नुमः यत्तु ते दृग्गोचराः भवन्ति, दृक्सिद्धाः भवन्ति च। पाठस्य अध्ययने वा पाठेऽस्मिन् कानिचित् पदानि सन्ति, येषां ज्ञानं तु अवश्यमेव कर्तव्यं। वस्तुतः क्षितिः अर्थात् पृथिव्याः पर्यवाची शब्दः, विक्षेपः अर्थात् सरः अस्मिन् सम्बन्धे विचार्यते। यथा वयं वदामः यत् ग्रहाणाम् अन्तराभावत्वं ग्रहणत्वम् अस्मिन् सम्बन्धे पश्यन्तु तावत् ध्यानेन वा अवधानतया शृणुताम्। विक्षेपो नाम सरः। वस्तुतः सूर्यस्तु क्रांतिवृत्ते भ्रमति, एवञ्च चन्द्रः स्वविमण्डले भ्रमति। अनयोः योगः तु असम्भवो एव भवति। परञ्च भूस्थाः जनाः एकस्मिन्नेव दृष्टिसूत्रे आगमनात् तेषां योगः वा ग्रहणं पश्यन्ति भूस्थाः जनाः। वस्तुतः ग्रहाणां केन्द्रान्तरम् एव सरनाम्ना व्यवह्रियते। चेत् अनयोः केन्द्रान्तरं शून्यं भवति तदा तु ग्रहणस्य सिद्धिः जायते। तदनन्तरं यत् खलु वर्तते अपरं पदम् आक्षः, अर्थात् दृक्कर्मस्य एको भेदः आक्षदृक्कर्मः, अर्थात् अक्षांशवशादुत्पन्नः आक्षदृक्कर्म इति। तदनन्तरं वर्तते आयनम्, अर्थात् दृक्कर्मस्य अपरः भेदः आयनदृक्कर्म। अनेनैव प्रकारेण वस्तुतः इत्थमपि सारल्येन वक्तुं शक्नुमः यत् चेत् कोऽपि दृश्यपदार्थस्य संसाधनार्थम् इच्छा वर्तते तर्हि दृक्कर्म संस्कारस्य उपयोगः कर्तव्यः। आगच्छतु अत्र पाठस्य चेत् सारांशरूपेण अध्ययनस्य इच्छा वर्तते वा पाठस्य का वर्तते सारांशिका वा पाठस्य किं वर्तते सारम्, अस्य प्रतिपादनं मया अत्र सम्यक्तया क्रियते। दृशः कर्म एव दृक्कर्म, अर्थात् शास्त्रोक्तविधिना गणितागतो ग्रहः क्रांतिवृत्तीयो रास्यादिको भवति। यद्यपि
सूर्येतरादृष्टुपलब्धाः ग्रहाः क्रांतिवृत्तात् सराग्रे पृष्ठे वा स्वस्वविमण्डले तिष्ठन्ति। यदा क्रांतिवृत्तस्थानाम् उदयास्तौ भवतः नो तदानीं सराग्रगतानां ग्रहाणाम् उदयास्तौ भवतः। यतो हि यदा क्रांतिवृत्तस्थं ग्रहस्थानं क्षितिजम् आयाति तदा किं भवति? कदम्बप्रोतवृत्तं क्षितिजवृत्तम् एव। अतः तदा स्थानं बिम्बं च तुल्यकालमेव क्षितिजे भवतः। अन्यथा कदम्बप्रोतवृत्तस्य क्षितिजान्तरित्वात् अंतरम् उत्पद्यते, तदेव दृक्कर्म इति कथ्यते। तत्तु आयन आक्षभेदेन दृक्कर्म द्विविधं भवति। आयन दृक्कर्मस्य प्रतिपादनम् अत्र मया कृतम् अस्ति, एवञ्च आयन दृक्कर्मस्य प्रतिपादनं मया कृतम् अस्ति, आयन दृक्कर्मस्यापि प्रतिपादनम् अत्र पाठेऽस्मिन् मया कृतं वर्तते। अनेनैव प्रकारेण पाठस्यास्य परिपूर्तिर्भवति। अयं पाठः परिपूर्तिम् एति इत्युक्त्वा प्रणमामि, विरमामि। जयतु संस्कृतं, जयतु भारतम्।